ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। Arunji, you can start. Followed by Geeta ji, Renuka ji, Shanta ji, and finally Sonal ji. ॐ ध्यानम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। ध्यानम् ॐ sorry once only, no? One Swami. ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहम् इत्येव विभावये भवानीम्। ॐ ऋषिरुवाच। ॐ ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। विभावये भवानी। ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं चापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच। अथ अष्टमोऽध्यायः ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। Shloka number 41. रक्तबीज तद नव अष्टमोऽध्यायः रक्तबीज 41. रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः। We have शरीतरः इति कृत्
No, I Okay, have there it is. Shariratah only. Anyone, if you have, it's wrong. Okay. Sharirataha only is correct. There are some printing, I think, there are some books. Sharitaraha. It's not Sharitaraha, though. Sharirataha. Pancham Mirte Tasil. Okay. Please read. रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यथा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यथा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदा सुरः समुत्पतति मेदिन्यां तत्प्रमाणस्तदा सुरः Samutpatati medinyan tatpramanastadasuraha. Samutpatati medinyan tatpramanastadasuraha. समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः समुत्पतति मेदिन्यां तत्प्रमाणस्तथासुरः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः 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 रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदा सुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यथा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यथा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा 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 भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः यदा शरीरतः अस्य शरीरतः रक्तबिन्दुः भूमौ पतति तदा तत्प्रमाणः सुरः मेदिन्याम् उत्पतति समुत्पतति रक्तबिन्दु
Rakta Bija, the Asura, Mahasura, Abhyayu, Yudham, Abhyayu, the previous shloka we saw, he came forward to fight. And his nature type is, even when a drop of blood from this Rakta Bija, the Asura body fall on the ground, then from the Rakta Bija, another Asura of his same size, stature will rise up from that Rakta Bindu, that which falls on the earth. From that Bindu, another Asura will come. So therefore he is indestructible. So how Devi is going to destroy, that's the story here. 42nd. युयुधे स गदापानिरिन्द्रशक्त्या महासुरः युयुधे स गदापानिरिन्द्रशक्त्या महासुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः युयुधे गदापाणिरिन्द्रशक्त्या महासुरः युयुधे स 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 गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् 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 युयुधे स गदापानिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदापाणिरिन्द्रशक्त्या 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 महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत्
युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् सः असुरः रक्तबीजः युयुधे, he fought. Kadapanihi, having a gada in his hand. Indra Shaktya, with the power of Indra, because he usurped the kingdom and the power of Indra. Therefore, Mahasuraha Gadapanihi, Gada Panu Yasya Saha. The one who has got gada in his hand, that he fought. Whereas now Devi manifested the form of the Aindri, Indrasya Shakti. Aindri Swavajrena, with the Vajrayuda. Raktabijam Athadayat. She hit the Raktabija. Athadayat. Thad means to hit, to strike. Kulishena Hatasyashu Bahususstravashonitam. Kulishena Hatasyashu Bahususstravashonitam. कुलिशेन हतस्याशु बहुसुस्रावशोणितम् कुलिशेन हतस्याशु बहुसुस्रावशोणितम् कुलिशेन हतस्याशु बहुसुस्रावशोणितम् कुलिशेन हतस्याशु बहुसुस्रावशोणितम् कुलुषेण हतस्याशु बहुसुस्रावशोणितम् कुलुषेण हतस्याशु बहुसुस्रावशोणितम् कुलिशेनाहतस्याशु बहुसुस्रावशोणितं कुलिशेना तत् हतस्याशु बहुसुस्रावशोणितम् कुलिशेन हतस्याशु बहुसुस्रावशोणितम् कुलिशेन हतस्याशु बहुसुस्रावशोणितम् समुत्तस्तुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः. समुत्तस्तुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः. समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समस्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः समुत्तस्थुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुसुस्रावशोणितम् समुत्तस्तुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः कुलिशेनाहतस्याशु बहुसुस्रावशोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः
कुलिशेनाहतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुश्रावशोणितं समुत्थस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुश्रावशोणितं समुत्थस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेनाहतस्याशु बहुशुश्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेनाहतस्याशु बहुशुश्रावशोणितं समुत्तस्थुस्ततो ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः कुलिशेन हतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः Kulishena hahatasya. Kulishena is Indra. The Vajrayuda. Ahata, han, hit. Ahatasya ashu. Ashu is avyaya. Bhagu susrava shonitam. Shonitam blood. Susrava sravati. So blood flowed from the body of the Rakta Bija. Then Samuttastuhu Samyak Uttishtanti. Tastuhu is Litlakara, Stadatu. Tataha, then Samuttastuhu rose up from the drops of the blood. Yodaha warriors who resembled Rakta Bija. And also having Parakrama, the valor, equivalent of him, is resembling him and is Parakrama. Yodaha, warriors, rose up from the drops of the blood. Yavantah patitas tasya sharira draktabindavaha. Yavantah patitas tasya sharira draktabindavaha. यावन्तः पतितास्त्तस्य शरीराद्रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः यावन्तः पतितास्तस्य शरीरा रक्तबिन्दवः यावन्तः पतिता तस्य शरीरात् रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः यावन्तः पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः
तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातस्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातस्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तावन्तः पुरुषा जातास्तास्तद्वीर्यबलविक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः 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 तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्तः पतितास्तस्य शरीराद् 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 रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्तः रक्तबिन्दवः तस्य शरीरात् पतिताः तावन्तः पुरुषाः जाताः तद्वीर्यबलविक्रमाः. As many drops of blood flowed from these bodies, so many that Purushaha, the persons were born, Jataha, equivalent to that size, courage, and Parakrama, strength, valor. So many Rakta Bijas formed. Then te chapayuyudhustatra Purusha Rakta Sambhavaha. ते चाप्युयुधुस्तत्र पुरुषा रक्तसम्भवाः ते चापि युयुधुस्तत्र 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 पुरुषा रक्तसम्भवाः ते चापि युयुधुस्तत्र
पुरुषा रक्तसम्भवाः ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातादिभीषणम् समं मातृभिरत्युग्रशस्त्रपातादिभीषणम् पातातिभीषणम् not पातादि माता पाताति sorry पातातिभीषणम् समं मातृभिरत्युग्र शस्त्रपातातिभीषणं समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् समं रत्युग्र रत्युग्र रत्युग्रशस्त्रपातातिभीषणम् समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपाताति ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातादिभीषणम् ते पातातिभीषणम् पातादि न दि ति पाताति correct पातातिभीषणम् ते चापि युयुधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणं ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणम् So raktasambhavaha purushaha, those are born from the drops of the blood. They are also yuyuduhu. They are also yuyuduhu samam matrabhihi saham. Matrabhihi saha, with the goddesses. They also fought. Ati ugra shastra pataihi atibhishanam. The most dreadful manner. Using the ati ugra shastra pataihi. By hurling the Ati Ugra,
Matrubhihi Atyugra. When Sandhi, when there's no Sandhi, Matrubhir Atyugra. Most dreadful weapon. Hurling it fearlessly, fiercely they fought with the Matrubhihi, Bhagavachana, with the goddesses. पुनश्च वज्रपातेन क्षतमस्य शिरो यदा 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 पुनश्च व्रजपातेन वज्र शतमस्य sorry वज्रपातेन वज्र पुनश्च वज्रपातेन क्षतमस्य शिरो यदा पुनश्च वज्रपातेन क्षतमस्य शिरो यदा पुनश्च वज्रपातेन शतमस्य शिरो यदा पुनश्च वज्रपातेन शतमस्य शिरो यदा पुनश्च वज्रपातेन क्षतमस्य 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 शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः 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 ववाह रक्तं पुरुषास्ततो जाता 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 सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः पुनश्च वज्रपातेन शतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः Shatam, पुनश्च not shata. Shata is shatam, that is wounded. Shatam, not shata. Ksha. Okay. सहस्रशः No, that first line. Read पुनश्च again. वज्रपातेन शतमस्य Not shatam, not shatam. Kshatam. Akshara. Kshatam. शतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः पुनश्च वज्रपातेन क्षतमस्य
शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः पुनः वज्रपातेन by the vajra astra vajrayuda shiraha yada kshatam asya, his head was kshata, hit, wounded, tada raktam bhavaha, blood flowed, vahati, सहस्रशः पुरुषाः ततः तेभ्यः रक्त बिन्दुभ्यः, from the drops of the blood, thousands of people rose up. वैष्णवी समरे चैनं चक्रेणाभिजगानः, वैष्णवी समरे चैनं चक्रेणाभिजगानः, वैष्णवी समरे चैनं चक्रेणाभिजघानः वैष्णवी समरे चैनं चक्रेणाभिजघानः वैष्णवी समरे चैनं चक्रेणाभिजगानः वैष्णवी समरे चैनं चक्रेणाभिजगानः वैष्णवी समरे चैनं चक्रेणाभिजगानः वैष्णवी समरे चैनं चक्रेणाभिजगानः वैष्णवी समरे चैनं चक्रेणाभिजघानः वैष्णवी समरे चैनं चक्रेणाभिजघानः वैष्णवी समरे चैनं चक्रेणाभिजघानः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम्, गदया ताडयामास ऐन्द्रीतमसुरेश्वरम्, गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् गदया ताडयामास ऐन्द्रीदमसुरेश्वरम् गदया ताडयामास ऐन्द्रीदमसुरेश्वरम् गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् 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 वैष्णवी समरे चैनं चक्रेणाभिजघानः, गदया ताडयामास ऐन्द्रीतमसुरेश्वरम्, वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीदमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीदमसुरेश्वरम् not tam, ऐन्द्रीतमसुतम् असुरेश्वरम्, not tam, ओके ऐन्द्रीतमसुरेश्वरम्. तमसुरेश्वरम् ओके वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास
ऐन्द्री तमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरम् Samare in the battlefield, Vaishnavi, Yenam, that is Asuram, Chakreda with her discus, Jabi Jaghana, she hit. And Aindri Tadaya Masa, Gadaya, Tadayati, Aindri with her Gada club, Tam Asreshwaram. Vaishnavi Chakra Bhinnasya Rudirasrava Sambhavaihi. वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः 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 सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः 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 सहस्रशो जगद्व्याप्तं तत्प्रमाणै महासुरैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः
वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः वैष्णव्याः चक्रेण भिन्नः रक्तबीजः वैष्णवी चक्रभिन्नस्य when by the Vaishnavi, by the discuss of Vaishnavi when he was wounded, it split. Then Rudira Srava Sambhavehi, Rudira, that flow of Rudira blood which flowed from the Raktabija, Rudira Srava Sambhavehi, Tat Pramanaihi Mahasurahi, this Jagat Sahasrashaha Jagat Vyaptam in thousands. This Jagat was filled up with thousands of such great asuras, Tat Pramanaihi, Raktabija Pramanaihi. Shaktya Jaghana Kaumari Varahi च तथासिना Shaktya Jaghana Kaumari Varahi च तथासिना शक्त्या जघान कौमारी वाराही च तथासिना शक्त्या जघान कौमारी वाराही च तथासिना शक्त्या जघानकौमारी वाराही च तथासिना शक्त्या जघानकौमारी वाराही च तथासिना शक्त्या जगानकौमारी वाराही च तथासिना शक्त्या जगानकौमारी वाराही च तथासिना शक्त्या जघानकौमारी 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 वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् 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 माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम्
माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् कौमारी शक्त्या जघान वाराही असिना जघान माहेश्वरी त्रिशूलेन तं रक्तबीजं. Simple shloka. Karta, Karana and Kriya is there. Then next shloka 50. Sachapi gadaya daityas sarva evahanat pratak. Sachapi gadaya daityas sarva evahanat pratak. सचापि गदया दैत्यः सर्वा एवाहनत् पृथक् सचापि गदया दैत्यः सर्वा एवाहनत् पृथक् सजापि गदया दैत्य सर्वा एवाहनत् पृथक् सजापि गदया दैत्य सर्वा एवाहनत् पृथक् स चापि गदया दैत्यः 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 सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः मातृकोपसमाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः
मातृः कोपसमाविष्टो रक्तबीजो महासुरः मातृकोपसमाविष्टो रक्तबीजो महासुरः मातृकोपसमाविष्टो रक्तबीजो महासुरः मातृः कोप समाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः सः असुरः गदया दैत्यः सः दैत्यः सर्वाः एव ahanath pratak he struck each one of them. Mata mataro mataha matram matro matriditiya kopa samavishtaha kopena samavishtaha filled with anger that mahasuraha raktabijaha he hit each of these goddesses. Okay, with this I think we'll stop here. Charanji, Yeah. this is a stupid question, but Brahmani could have come and sprinkled water on him and made him powerless, right? Maybe there is no water from Kaveri. That's right. Karnataka is not giving us, so that's right. See, I don't know. Okay. Nobody can answer this, huh? Yes. Even Brahmaji cannot answer this. Okay. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. Maybe all this may look only of war, etc., but you have to chant this with bhakti. That will give its phalam.
There may be some mantra hidden in that, but there is no commentary like that available. All the commentaries just to describe the stories only. It doesn't give any esoteric meaning in the sense. So we have to understand, general sense, we have to understand it has got some esoteric sense. And from one seed, multiple thing comes, maybe from our unconscious. That's how we have to. All these asuras are inside. From one thing, other thing comes up. So many. Rakta Bija is one, we can take it as one karma. One karma you destroy, other karma comes up. So many karmas will come. So that is Rakta Bija. Rakta Bija, what is Rakta Bija other than the karma? Right? That is the asura. One is destroyed, not it will go away. Other thing will come in its place. It keeps on coming one after the other. So that is Rakta Bija. So we have to use all the goddesses. They have to be, that is, from different devata, different resembling different natural or for that, the forces. The Shakti is required to handle them. So it requires, it's not an easy task. Right? Okay. That's why Arjuna also asked, Atakyena prayuktoyam papam charati purushaha anichannabi varsneya baradiva niyojitaha. Propelled by this karma, people commit papa. Right? But what is that which makes it happen? That is, karma is, so one is karma is replaced by other karma. Only the form is different, but it's same. Okay. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶರಣ್. ಧನ್ಯವಾದ.